ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्यादिरन्दवक्त्राद्या पारिक्षन्त्या परशतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषं पराशरात्मजं वन्दे सुअतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैवरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। श्रीयुधिष्ठिर उवाच इमेऽहं दैवतं लोके इं वाप्येऽहं परायणं स्तुवन्तम् अमर्चन्त प्राप्तनुयुर्मानवा शुभम्। ओ धर्म सर्वधर्माणां भवतः परमो मतः इं च मुच्यते जन्तु जन्म संसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोऽस्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यं च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिघो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः। यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चे नरः सदा परमं यो महत्तेज परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययपिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तथा देवो भगवान् देवकीसुतः अमृतांशुद्भवो बीजं शक्तिर्देवकी नन्दनः त्रिसामहृदयं तस्य शान्त्यर्थे विनियुज्यते।
विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् केशवः पातु मे पादौ जम्घे नारायणो मम माधवो मे पदीं पातु गोविन्दो गुह्यमेव च नाभिर्विष्णुस्तु मे पातु जठरं मधुसूदनः उरस्त्रिविक्रमः पातु हृदयं पातु वामनः श्रीधरः पातु मे कण्ठं ऋषिकेशो मुखं मम पद्मनाभस्तु नयने शिरो दामोदरो मम एवमेतानि नामानि जप आले विशेषदः मिम्यसेदात्मरक्षार्थं सर्वमङ्गलसिद्धये अस्य श्रीविष्णोर्दिव्य सहस्रनामस्तोत्र महामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतांशुन्भवो भानुरीति बीजं देवकीनन्दन सृष्टेदिशक्तिः उद्भव शोभनो देव इति परमो मन्त्रः शङ्खबृन्नन्द ईचक्रीदि ईलकम् शाङ्कन्धन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामगसामेति अवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शन आल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे विनियोगः ध्यानम् क्षीरोधन्यप्रदेशे शुचिमणिविलससैकते मौक्तिकानां माला क्लुप्तासनस्तस्फटिकमणिनिभैर्मौक्ति ऐर्मण्डिताङ्गः शुभ्रैरम्भ्रैरधभ्रैरोऽपि विरचितैर्मुक्तपीयूषवर्षैः आनन्दनीलपुनीयादरि नलिनगदा शङ्खपाणिर्मुकुन्दः भूपादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे अर्णवाशा शिरोधैर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्दस्तयस्यं विश्वं सुरनरहगो भोगि गन्धर्वदैत्य चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तम् अमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् मेघश्यामं पीत औषेयवासं श्रीवत्सागम् अस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम् सशङ्खचक्रं स इरीडकुण्डलं स पीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभि औस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याममायताक्षामलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये ॐ नमो भगवते वासुदेवाय ॐ विश्वं विष्णुर्वष्टारो भूतभव्यभवत्प्रभुः भूतभृद्भावो भूतात्मा भूतभावनः
भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययः पुरुषः साक्षी प्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्ताणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभूशम्भुरादित्यपुष्कराशो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमरप्रभुः विश्व अर्पामनुस्त्वष्टास्तविष्टस्तविरो ध्रुवः अङ्ग्राह्य शाश्वत कृष्णो लोहिताक्ष प्रतर्दनः प्रभूतस्त्रिय धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श हृदज्ञ हृदिरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजाभवः अह संवत्सरो व्याळ प्रत्यय सर्वदर्शनः अजत् सर्वेश्वर सिन्ध सिन्धि सर्वादिरच्युतः वृषा अभिरमेयात्मा सर्वयोगविनिसृतः वसुर्वसुमना सत्यः समात्मा संविद समः अमोघ पुण्डरी आक्षो वृष अर्मा वृषा हृदिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिषुजिस्रवाः अमृतशाश्वतस्ताणुर्वरारोहो महातपाः सर्वगः सर्वविद्वानुर्विक्षसेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्तविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष हृदा हृदः चतुरात्मा चतुर्व्यूह चतुर्दंष्ट्र चतुर्भुजः ब्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघा शुचिरूर्जितः अतीन्द्रसंग्रहः सर्गो धृदात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशवपुः श्रीमानमेयात्मा महादिदृक् महेशासो महीभर्ता श्रीनिवास सदाङ्गदिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पदिः मरीचिर्दमनो हंस सुवर्णो भुजगोत्तमः हिरण्यनाभसुदः पद्मनाभ प्रजापतिः अमृत्यु सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणशास्ता विसृदात्मा सुरारिः गुरुर्गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो निमिषशृङ्गी वाचस्पतिरुदारधीः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृद संप्रमर्दनः अह संवर्त ओ वन्दिरनिलोधरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृङ्गिश्वभुङ्गिभुः सत्कर्ता सत्कृद साधुर्जन्युर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टशिष्ट ऋचुचिः सिन्धार्थ सिन्ध सङ्कल्प सिन्धिद सिन्धिसाधनः वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैरूपो बृहद्रूपशिपिविष्ट प्रकाशनः
ओजस्तेजोद्युतिधर प्रआशात्मा प्रतापनः वृद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुल्भवो भानुशशबिन्दुसुरेश्वरः औषधं जगदः सेतुः सत्यधर्मः पराक्रमः भूतभव्यभवन्नाथः पवनपावनो नलः आम आम ऋतान्द आम आम प्रदप्रभुः युगादिहृद्युगावर्तो नै अमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्दजित् इष्टो विशिष्टशिष्टेष्ट शिखण्डी नहुषो वृषः क्रोधः क्रोध अर्थ विश्वबाहुर्महीधरः अच्युत प्रथित प्राण प्राणदो वासवानुजः अपानिधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशो अस्तारणस्तारशूरशौर्यजनेश्वरः अनुकूलशदावर्त पद्मी पद्मनिभेषणः पद्मनाभो अरविन्दाश पद्मगर्भः शरीरभृत् महर्निरुन्द्रो वृद्धात्मा महाशो गरुडध्वजः अतुलशरभो भीमसमयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिं जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताशनः उल्भवक्षोभनो देव श्रीगर्भः परमेश्वरः अरणम् आरणम् अर्ता विअर्ता गहनो गुहः व्यवसायो व्यवस्थाना संस्थानस्थानदो ध्रुवः परर्दि परमस्पष्ट स्तुष्ट स्पुष्ट शुभेक्षणः रामो विरामो विरतो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणदः प्रणवपृथुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शन आला परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्ताविरस्तानो प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूर्धर्मयूपो महापगः नक्षत्रमेभिर्नक्षत्री शमक्षामत्समीहनः यज्ञयुञ्जो महेजश्च ऋदुसत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मा सुघोषः सुगतः सुहृत् मनोहरोचितः क्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नै आत्मा नै अकर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुब्धा धर्मर्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता हृदलक्षणः गभस्तिमेमि सत्त्वस्था सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्गोप्ता अपीन्द्रो भूरि दक्षिणः सोमपो मृदवत् सोमा पुरुजित् पुरुषोत्तमः विनयो जयः सत्यसन्धो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दोमिदविक्रमः अम्भो निधिरनन्दात्मा महोदधिशयोन्दः अजो महार्ह स्वाभाव्यो जितामित्र प्रमोदनः आनन्दो नन्दनो नन्द
सत्यधर्मा त्रिविक्रमः महर्षि अपिलाचार्य हृदज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गहृदादहृत् महावराहो गोविन्द सुशेषण अनाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्र गदाधरः वेद स्वाङ्गोचिद कृष्णो दृढसङ्घर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनः भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गदि सप्तमः सुधन्यो खण्ड परशुर्दारुणो द्रविणप्रदः दिवस्पृक् सर्वदृक्व्यासो वाचस्पतिरयो निजः त्रिसामा सामगः सामा निर्वाणं भेषजं विषत् सन्न्यास ऋचमशान्दो निष्ठा शान्तिपरायणः शुभाङ्गः शान्तिदस्रष्टा कुमुद कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमऋचिवः श्रीवत्सवक्षा श्रीवासा श्रीपदी श्रीमतांवरः श्रीद श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्री अरश्रेया श्रीमाब्दो अत्रयाश्रयः स्वक्ष स्वङ्गस्यतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा स कीर्तिश्चिन्य संशयः उदीर्ण सर्वतश्चक्षुरनीश शाश्वतस्थिरः भूषयो भूषणो भूदिर्विशो अशो अनाशनः अर्चिष्मानर्चिद कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नो मिदविक्रमः आलनेमिनिहा वीरशौरिशूरजनेश्वरः त्रिलो आत्मा त्रिलो एष एष व एषिहा हरिः आमदेव आमपाल आमि आन्दहृदागमः अनिर्देशवपुर्विष्णुर्वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्म ऋक्ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महारमो महार्मा महातेजा महोरगः महारदुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोदारणप्रियः पूर्णपूरयिता पुण्या पुण्यकीर्तिरनामयः मनोजवस्तीर्थ अरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गति सत्हृदि सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठा सन्निवास सुयामुनः भूतावासो वासुदेवा सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोता पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अने अमूर्तिर्व्यक्ता शतमूर्तिशताननः एको नै असव इं यत्तत्पदमनुत्तमम् लो अबन्धुर्लो अनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वरागश्चन्दनाङ्गदी वीरः विषमशून्यो घृधा शरीरचलश्चलः अमानीमान्यधो मान्यो लो अस्वामी त्रिलो अदृक् सुमेधा मेधजो धन्या सत्यमेधाधराधरः तेजो वृक्षो द्युतिधर सर्वशस्त्रभृतांवरः प्रग्रहो निग्रहो व्यग्रो न्यायशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदे अपात्
समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गोलो असारिङ्ग स्तुतं दुस्तं तु वर्धनः इन्द्र अर्मा महा अर्मा हृद अर्मा हृदागमः उल्भव सुन्दर सुन्दो रत्ननाभ सुलोचनः अर्को वाजसन शृङ्गी जयन्त सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्वागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः उमुद उन्दर उन्द पर्जन्य पावनो निलः अमृताशो मृदवपु सर्वज्ञ सर्वतोमुखः सुलभ सुव्रत सिन्धा शत्रुजिश्चत्रुतापनः न्यन्द्रो दोम्धुम्बरोषोत्था चाणूरान्द्रनिषूदनः सहस्रार्चि सप्तजिह्वा सप्तैधा सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयहृद्भयनाशनः अनुर्बृहदृशस्थूलो गुणभृङ्गिर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः भार्यभृत् योगी योगीश सर्व आमदः आश्रमश्रवणः श्यामा सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजित सर्वसहो नियन्ता नियमो यमः सत्त्ववान् स्वाति असत्या सत्यधर्मपरायणः अभिप्राय प्रियार्होर्हा प्रियहृत्प्रीतिवर्धनः विहाय सगतिर्ज्योति सुरुचिर्हुतभुङ्खिभुः रविर्विरोचन सूर्य सवितरविलोचनः आनन्दो हुतभुग्भोक्ता सुखदो नैअजोग्रजः अनिर्विण्ण सदामर्षि लो आधिष्ठानमल्भुतः सनासनातनतम अपिल अपिरव्ययः स्वस्ति द स्वस्ति ऋत्स्वस्ति स्वस्ति भु स्वस्ति दक्षिणः अरौद्र उण्ढली चक्री विक्रमूर्जितशासनः शब्दातिगशब्दसः शिशिर शर्वरी अरः अक्रूरपेशलो दक्षो दक्षिणक्षमिणाम्बरः विन्दुत्तमो वीतभय पुण्यश्रवण कीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणच्छन्दो जीवनपर्यवस्थितः आनन्दरूपो आनन्दश्रीर्जितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिरां गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वङ्गसत्पथाचारा प्राणदः प्रणवपणः प्रमाणं प्राणनिलया प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविन्दे आत्मा जन्म मृत्युञ्जरातिगः भूर्भुवः स्वस्तरस्तरा सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्ञ यज्ञाङ्गो यज्ञवाहनः यज्ञहृद्यज्ञहृद्यज्ञे यज्ञभुग्यज्ञसाधनः यज्ञादहृद्यज्ञगुह्यमन्यमन्नाद एव च आत्मयोनि स्वयं जातो वैघानसामगायनः देव ईनन्दनस्रष्टा श्रीदेश पापनाशनः शङ्खबृन्नन्दही चक्री शार्ङ्गधन्वागदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नम इति वनमाली गदिशार्ङ्गी शङ्खी चक्री च नन्दई श्रीमन्नारायणो विष्णुर्वासुदेवाभिरक्षतु
इतीदं कीर्तनीयस्य एषवस्य महात्मनः नाम्नां सहस्रं दिव्यनामशेषेण प्रकीर्तितम्। या इदं शृणुया नित्यं यश्चाभिपरिकीर्तयेद् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः। वेदादङ्घो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्योधनसमृद्धस्य च शूद्रः सुखमवाप्नुयात्। धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात्। आमानवाप्नुयात् आमी प्रजार्थी प्राप्नुयात् प्रजां। भक्तिमान्यः सदोत्थाय शुचिस्तग्धमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत्। यश प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलं श्रियमाप्नोति श्रेय प्राप्नोत्तमम् न भयम् उचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः। रोगार्तो मुच्यते रोगात् बन्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तु मुच्येतापन्यापदः। दुर्गान्यतितरत्याशु पुरुषः पुरुषोत्तमः स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः। वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम्। न वासुदेव भक्तानामशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते। इमं स्तवमधीयान श्रद्धा भक्ति समन्वितः युज्येतात्म सुखशान्ति श्रीधृति स्मृति कीर्तिभिः। न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति हृदपुण्यानां भक्तानां पुरुषोत्तमे। द्यौस चन्द्रार्कनक्षत्रा घं दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः। ससुरासुरगन्धर्वं सयक्षोरघराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम्। इन्द्रियाणि मनोबुद्धि सत्त्वं तेजो बलं धृतिः वासुदेवात्मा आन्याहुः क्षेत्रं क्षेत्रज्ञ एव च। सर्वगमानमाचार्य प्रथमं परिकल्पते आचार्य प्रभवो धर्मो धर्मस्य प्रभुरच्युतः। ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम्। योगो ज्ञानं तथा साङ्ख्यं विद्याशिल्पादि कर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात्। एको विष्णुर्महद्भूतं पृथक् भूतान्यनेकशः त्रीं लोकान् व्यापभूतात्मा भुङ्क्ते विश्वभुगव्ययः। इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितम् पठेद्य इच्छेत् पुरुषः श्रेया प्राप्तुं सुखानि च। विश्वेश्वरमजं देवं जगदः प्रभुमव्ययम् भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् न ते यान्ति पराभवम्। ॐ नम इति। अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तमा भक्तानामनुरक्तानां त्राता भव जनार्दन। श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेन श्रोयेण स्तुत एव न संशयः स्तुत एव न संशयः। ॐ नम इति। श्रीव्यास उवाच
वासनाद्वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते। श्रीवासुदेव नमोऽस्तु ते। ॐ नम इति। श्रीपार्वत्युवाच येनोपायेन लघुना विष्णोर्नाम सहस्रम् पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो। श्री ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने। श्रीराम नाम वरानन। ॐ नम इति। ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। सञ्जय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मां ये जना पर्युपासते तेषामित्याभियुक्तानां योगक्षेमं वहाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। आर्ताविषण्णाशिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखा सुखिनो भवन्तु। इति श्रीमहाभारते आनुशासनिके पर्वणि दानधर्म भीष्मयुधिष्ठिरसंवादे श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रं सम्पूर्णम्। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणेति समर्पयामि।